ఓం శ్రీ మహాగణాధిపత్యేనమ్మ శ్రీ గురుభ్యోన శ్రీ మాతేన శ్రీ మహాలక్ష్మి స్థావ ఈ స్తోత్రం పూజాకాలంలో శ్రద్ధాభక్తులతో నిత్యం పఠించిన లేదా విన్న మహాపుణ్యం లభిస్తుంది అంతేకాదు సుజ్ఞానం కలుగుతుంది సుఖము మోక్షము శుభము సంపద అన్నీ లభిస్తాయని పెద్దలు చెప్తున్నారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు పెట్టాను వాటిని విని గతవంతం కృపకు పాటలు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ మహాలక్ష్మి స్థవ నారాయణ వాచా దేవి తాం స్తోతుమిచ్చామి बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीं अत्यनिर्वचनीयां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्मनसोः पारं किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यादिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वै वेदानां वैवेदविदां जननीं वर्णयामि किं यया विना जगत् सर्वमबीजं निष्फलं ध्रुवं यथास्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीदजगतां माता रक्षास्मानति रक्षास्मानुतिकातरान् वयं त्वच्चरणां भोजे शरणं गताः नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः सर्वज्ञायै सर्वदायै महालक्ष्मी नमो नमः कुपुत्राः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभ्य इव मेहे मातर्देहि दर्शनं कृपां कुरु कृपा सिन्धो त्वमस्माद्भक्तवत्सले इत्येवं कथितं वत्स पद्मायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदप्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन इति श्रीब्रह्मवैवर्तमहापुराणे गणपतिकण्डे द्वाविंशोऽध्याये नारदनारायणसंवादे श्रीलक्ष्मीस्तवः सर्वं शिक्षार्पणमस्तु